महालक्ष्मीर्महाकाली महाकन्या सरस्वती। महासरस्वती देवी भक्तानुग्रहकारिणी। ईशावास्या महामाया महादेवी महेश्वरी। स्वर्लोकपरमा शक्तिर्मातृका जीवरूपिणी। नित्या सर्वगतानन्ता नित्यानन्दा निरञ्जना। नित्यप्रकाशिनी देवी स्वप्रकाशस्वरूपिणी। त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा। वाङ्मात्रा च महारात्रिः कालरात्रिस्त्रिलोचना। महाकाली कपाली सा महागौरी तिलोत्तमा। काली कराली विक्रान्ता कामाक्षी कामदा शुभा। चण्डिका चण्डरूपा च चामुण्डा लिङ्गधारिणी। त्रैलोक्यविजया देवी त्रैलोक्यविजयोत्तमा। सिद्धलक्ष्मीर्महालक्ष्मीर्मोक्षमार्गप्रदायिनी। उमा भगवती दुर्गा चण्डी दाक्षायणी परा। प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया। पार्वती च रमा देवी ब्रह्मविद्यप्रदायिनी। अरूपा बहुरूपा च विद्रूपानन्तरूपिणी। पञ्चभूतात्मिका वाणी पञ्चैका पञ्चरूपिणी। शक्तिदा पूजिका पडित्कर्मुक्तिभुक्तिप्रदाम्बिका। गायत्री साङ्ख्यसम्भूता सावित्री प्रणवामृता। देवमाता सुरेशानी वेदगर्मात्मिका धृतिः। सङ्ख्या जातिः क्रिया व्यक्तिः प्रकृतिर्मोहिनी महाम्। यज्ञविद्या महाविद्या गुह्यविद्या विभावरी। ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा। दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी। सहस्रादित्यसङ्काशा चन्द्रिका चन्द्ररूपिणी। अकारादिक्षकारान्ता मातृका वर्णरूपिणी। समाशान्ता च सावित्री गायत्री प्रणवाक्षरा। शाकम्भरी वैष्णवी च सर्वदेव नमस्कृता। नवदुर्गा विशालाक्षी करवीरनिवासिनी। अब्जिका कौलिका शास्त्री वीणा पुस्तकधारिणी। सर्वशक्तिस्त्रिशक्तिश्च ब्रह्म विष्णु शिवात्मिका। इडा पिङ्गल मध्यस्था मृणालतनुरूपिणी। यज्ञसेना ध्रुवा दीक्षा दक्षिणा सर्वमोहिनी। अष्टाङ्गयोगिनी देवी निर्बीजा ध्यानगोचरा। सर्वतीर्थस्थिता सिद्धा भूपर्वतनिवासिनी। वेदशास्त्र ब्रह्मरूपा षडङ्गपदविक्रमा। शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी। व्रतिनी मौनिका देवी ब्रह्माणी ब्रह्मचारिणी। एकाक्षरपरा तारा तारका भयभञ्जनी। ऋतम्भरा निराधारा निराकाराधिकाक्षरा। राका कुहूरमावस्या पौर्णमासी महाद्युतिः। सिनीवाली विशालाक्षी रक्षोघ्नी पुष्टिकारिणी। दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी। जया च विजया चैव जयन्ती चापराजिता। युद्धावहा महादेवी सर्वभूतनिवासिनी। अयुता युद्धरूपा च प्रशान्ता सर्वरूपिणी। समुद्रवसनेशानी ब्रह्माण्डश्रोणिमेखला। पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा। शारदा शाङ्करी धारा सर्वशस्त्रास्त्रधारिणी। गङ्गा सरस्वती वेणी यमुना नर्मदा तथा। रक्ता पीता सिता शर्वा सर्ववर्णा निरीश्वरी। गुर्वी कात्यायनी शुभ्रा संसारार्णवतारिणी। कपिला कर्णिका शोणा मल्लिका नवमल्लिका। कौशिकी च क्रिया देवी सबला चक्रिका स्थिता। सर्वभक्त्यात्मिका पडित्तर्विभक्तिर्विजयात्मिका। दिग्वासा नववासा च कर्णिका कमलोद्भवा। श्रीसूक्तलक्षणा देवी दुर्गा सूक्तप्रबोधिनी। श्रद्धा मेधा धृतिः प्रज्ञा धारणा शान्तिरेव च। श्रुतिस्मृतिर्धुतिर्धन्या वधिरेष्टा मनस्विनी। विभक्ता वैष्णवी माया सर्वमाया प्रभञ्जनी। महेन्द्री मानपुष्टाङ्गी महेन्द्रातालरूपिणी। अवस्थात्रय निर्मुक्ता सर्वरोगविवर्जिता। येषणात्रय निर्मुक्ता गुणत्रय विवर्जिता। योगज्ञानैकरम्या च योगज्ञानपरायणा। त्रयी विश्वा विशोकाख्या वेदान्तज्ञानरूपिणी। भारती कमला भाषा पद्मा पद्मावती प्रिया गौतमी गोमती गौरी नरहंस प्रवाहिनी। नारायणी प्रमाधारा जाह्नवी शङ्करात्मिका व्याघ्रचर्म परिधाना नागयज्ञोपवीतिनी। निर्मासा भस्मदिग्धाङ्गी ब्रह्मकालस्वरूपिणी विशीर्णा च विशालाक्षी छाया देवी सुरेश्वरी। चित्रघण्टा सुनन्दा श्रीर्मालिनी मनुसम्भवा स्तम्भना स्तम्भिनी वीणा भ्रामिणी वारुणी कृतिः। मोहिनी द्वेषिणी घोरा ह्यघोरारुणरूपिणी रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी। देवदूती महादूती स्वप्नदुर्गाष्टभैरवी सूर्यचन्द्रार्धमात्राया ग्रहनक्षत्ररूपिणी। बिन्दुनादकलातीता बिन्दुनादकलात्मिका दुर्जना दुर्जयाकारा कला।